गणानां गणपतिं हवामहे कविं कवीनामुपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पदा नः शृण्वन् नोतिभिस्सीदसादनम्। ॐ श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनां विद्रवतु। ॐ सरस्वत्यै नमः। ॐ कद्रुद्राय प्रचेतसे मेढुष्टमाय दव्यसे ऊचेम सन्तामुनृते यथा नोदितिकरत्पुष्पेभ्यो यथा गवे यथा आतोकाय रुद्रियं यथा नो मित्रो वरुणो यथा रुद्रशिखे दधि यथा विश्वे सदोषासः गातपातिं मेधपातिं रुद्धञ्जलासुभेषजं तच्चयो सुम्नमीमहे यशुप्रीव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानां वसुः सन्नक्कर्त्यर्वदेषु गम्येशाय वेश्ये दिव्यो नारिभ्यो कवे अस्मे सोम श्रीमतीनिधेहि शतस्यानुरां महिस्रवस्तु विन्दृणं मानसोमपरिपादं मारातयो जुहुरुन्दा आन इन्दो वाजे एवजायास्ते प्रजा अमृतस्य परस्मिन्दामृतस्य मूर्धानवा सोमवेनाभूषन्ति सोमवेदः